नितान्ता गतापि भक्तिवर्षिता परिमादिदेव तं स्वीयकल्मषि गणोन्मथनाय देव स्वधोदके रविनयामि महाभिषेकम् ॐ ह्रीं श्रीं क्लीं ऐं वरं वं वं हंसं तं तं वं वं मं मं हं हं सं सं तं तं पं पं झं झं झिं झिं श्रीं श्रीं द्रां द्रां ह्रीं ह्रीं द्रावे द्रावे नमो अर्हते भगवते श्रीमते पवित्रजने जिने भवशेषयामि स्वाहा तीर्थोतं भवेरे क्षीरवारि निरूपके स्नप्यामि स्वजन्मतान् जिनान् सर्वान् सिद्धिनान् ॐ ह्रीं श्री विश्वादिवीरान्त जलेऽपि स्नप्यामीति स्वाहा ॐ ह्रीं श्री विश्वादिवीरान्त जलेऽपि स्नप्यामीति स्वाहा ॐ ह्रीं श्री विश्वादिवीरान्त जलेऽपि स्नप्यामीति स्वाहा सकल गुणनाथं सौजनीन्द्रं सुरेन्द्रेण विशक्तिमाप्तमिस्नात्मस्नापयामः यदि विश्वन्वारां बिन्दुरेकोऽपि नृणां प्रभवति विधातुं भुक्ति सन्मुक्तिलक्ष्मी एव रमस्य अवसारगतिविद्याणमो अर्हन्ताणं सर्वशान्ते ह्रीं श्रीं क्लीं एव रमस्य अवसारगतिविद्याणमो अर्हन्ताणं सर्वशान्ते ह्रीं श्रीं क्लीं एव रमस्य अवसारगतिविद्याणमो अर्हन्ताणं सर्वशान्ते ॐ ह्रीं जगशान्तिकराय श्री शान्तिनाथाय नमः सर्वद्रवशान्ते ॐ ह्रीं जगशान्तिकराय श्री शान्तिनाथाय नमः सर्वद्रवशान्ते ॐ ह्रीं जगशान्तिकराय श्री शान्तिनाथाय नमः सर्वद्रवशान्ते सम्पूज्यकारा